भवान् भा महाप्राण भीष्मश्च भी महाप्राण भीष् श षण्मुख श भीष्मश्च मश् श like in Shiva मेलिक श भवान् भीष्मश्च कर्णश्च कर्ण not कर्ण कर्ण कर्णश्च कृपश्च कृपश्च समितिञ्जयः अश्वत्थामा था महाप्राण अश्व not अस्व अश्वत्थामा विकर्णश्च again अणा अश्वत्थामा विकर्णश्च सौमदत्तिस् तथैव च सौमदत्तिस् here it is not sh सौमदत्तिस् 2 t's stress it तीकिता होतु उत्ति चप्पाली सौमदत्तिस् तथैव च थै महाप्राण भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च अश्वत्थामा विकर्णश्च सौमदत्तिस् तथैव च सौमदत्तिस् तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस् तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस् तथैव च भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च अश्वत्थामा विकर्णश्च अश्वत्थामा विकर्णश्च सौमदत्तिस् तथैव च सौमदत्तिस् तथैव च सौमदत्तिस् तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस् तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस्
तथैव च अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् च respected yourself, Bhishmaha cha, Bhishma also, Karnaha cha, and also Karna, Samitinjayaha, one who is victorious in war, Kripaha cha, Kripacharya also, Tatha eva, similarly, Ashwathama, Ashwathama, Vikarnaha cha, Vikarna as well, Saumadattihi, and the son of Somadatta. Yourself, Bhishma, Karna, the victorious Kripa, Ashwathama, Vikarna, the son of Somadatta, who is Bhurishrava's, and several others are highly skillful warriors on our side. Bhavancha, Pujulaina Meeru, Bhishmahacha, Bhishma Pitamahudu, Karnahacha, Karnudu, Samitinjayaha, Yuddhalalo గెలిచేటటువంటి కృపహచ కృపాచార్యుడు తథా ఏవ అదే విధంగా అశ్వత్థామ అశ్వత్థామ వికర్ణహచ వికర్ణుడు సౌమదత్తి సోమదత్తుని కుమారుడైన భూరిశ్రవుడు అందరూ ఉన్నారు. మన పక్షంలో యుద్ధ విశారదులైన మీరు, భీష్మాచార్యులు, కర్ణుడు, యుద్ధ విజయుడైన కృపాచార్యుడు, మీ కుమారుడైన అశ్వత్థామ, వికర్ణుడు, సోమదత్తుడి కుమారుడైన భూరిశ్రవుడు మొదలైన ప్రముఖులెంతో మంది ఉన్నారు. భవాన్ భీష్మశ్చ కర్ణశ్చ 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 కృపశ్చ సమితింజయః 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 భవాన్ భీష్మశ్చ కర్ణశ్చ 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 కృపశ్చ సమితింజయః
भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च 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 सौमदत्तिस्तथैव च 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 अश्वत्थामा विकर्णश्च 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 सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च